महामृत्युञ्जय कवचम् विनियोग। ॐ अस्य श्रीमहामृत्युञ्जय कवचस्य श्रीभैरव ऋषिः गायत्री छन्दः श्रीमृत्युञ्जय रुद्रो देवता। ॐ बीजं जूं शक्तिः सह कीलकम् औमिति तत्त्वं श्रीचतुर्वर्गफलसाधनाय पाठे विनियोगः। चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते तत्रस्थं चिन्तये साध्यं मृत्युप्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। श्रीशिवो वै ललाटं च ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठो वदान्नेत्रे कपर्दीमे वदात्कृति विलोचनो वदाद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघट्प्रदोष्ठौ मे कृत्तिकाम्बरः। अनुं मे हाटकेशानो मुखं बटुकभैरवः। स्कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुरिसंयुतान्। स्तनौ तारापतिः पातुः वक्षः पशुपतिर्मम। कुक्षिकुबेरवरदः पार्श्वौ मे मारशासनः। सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायादूरुमेन्धकघातकः। जागरुको वताज्जानु जङ्घे मे कालभैरवः। गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः। पूर्वं बलविकर्णो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः। नैऋत्यां शम्भुरप्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा महामृत्युञ्जयस्य मां। रणे राजकुले द्यूते विषये प्राणसंशये। पायादों जूं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोदयः। सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं ऋषिलोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। या इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रून् जयं लभेत्। जयं कृत्वा गृहं देवी स प्राप्स्यति सुखं पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। जय जय इति श्री महामृत्युञ्जय कवचं सम्पूर्णं। श्रीशाम्ब सदाशिवार्पणमस्तु।